शुक्लाम् वरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये व्यासम् वसिष्ठ न प्रारम् शक्तेः पोत्रमकल्मषम् पराशरात्मजम् वन्दे शुकतातम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्म वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे ओम् नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमर्चन्त प्राप्नुयुर्मान वा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्य रे जन्तुर्जन्म संसार बन्धनात् श्रीभीष्म उवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः स ततोत्थितः समेव चात्ययन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् स्तुवन् च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूत भवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम्स्तवैरच्चेन्नरः सदा परमं यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो व्ययक्रिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयन् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः तथा देवो भगवान् देवकी सुतः अमृताम् शुद्भवो बीजम् शक्तिर्देवकी नन्दनः तृसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभु विष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता शुद्भवो भानुरिति बीजम् श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्ख वृन्नन्दकीचक्रीतिकीलकम् शाङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामरः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्री इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदनवत् प्रदेशे शुचि मणि साथ मौक्तिकानाम् माला निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तबीयूष वर्षैः आनन्दीन पुण्यादरि नरिन गदा शङ्ख पाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वीर सुरनिनश्चन्द्र च नेत्रे कर्णावाशाशिरो द्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुर भोगि गन्धर्वदैत्यैः चित्रम् रं रम्यते तम् त्रिभुवन वपुषम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारम् भुजन शयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगन सदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमल नयनम् योगि हृध्या गम्यम् वन्दे विष्णुम् भव सर्वलोकैकनाथम् मेघश्यामम् पीत कौशेयवासम् श्रीवत्साङ्कम् कौतुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय विष्णुम् वन्दे सर्वलोकैकनाथम् नमः भूभृते अनेकरूपरूपाय विष्णवे प्रभ स स सहार नमामि विष्णुम् शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत् साङ्कित वक्षसम् रुक्मिणी सत्यभामाभ्यां सहिदम् कृष्णमाश्रये विश्वम् विष्णुर्वषत्कारो भूतभव्य भवत्प्रभुः भूतकृभूतवृद्भावो भूतात्मा भूतभवनः। भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहव पुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भव नो प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुरादित्यः पुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्पष्टास्थविष्ठस्थविरोद्ध्रुवः अग्राह्यै शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकुब्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणदप्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमीधन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष्य कृतज्ञकृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेत प्रजा भवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपि रमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशि रामभ्रुर्विश्वयो निःशुचिश्रवाः अमृतशाश्वतस्थाणुर्वरालोहो महतपाः सर्वदः सर्वविद्भानुर्विश्वक्सेनोजनार्दनः वेदो वेद विदव्यङ्गो वेदाङ्गो वेद वित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः द्विजः अनघो विजयो जेता विश्वयो निः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानने आत्मा महादृधृत् महे मही भर्ता श्रीनिवासः सतङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धि स्थिरः अजो दुर्मर्शण शास्ता विश्रुतात्मा सुरारिभा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष स्रग्ी वाचस्पतिरुदारधीः अग्रणी द्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अधः संवर्तको भङ्गिरनिरो धरणीधरः सुप्रसादप्रसन्नात्मा प्रसन्नात्मा विश्वधृक् विश्व सत्कर्ता सत्कृतः साधु नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट सिद्धार्थसिद्धसङ्कल्पः सिद्धितः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्व वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपशिपिमिष्ट प्रकाशनः ओजस्तेजोऽभ्युदि प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्कर द्युतिः अमृताम् शुद्धवो भानुः शशबिन्धुः सुरेश्वरः औषधम् जगदः सेतुः सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः कामः कामप्रद प्रभुः युगादिकृद्युगावत्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नघुषो वृषः क्रोधः क्रोध कृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथिथ प्राण प्राणदो वासवानुजः अपाम् निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्द धुर्यो वरदो वायुवाहनः सुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तारशूरश्शौरिर्जनेश्वरः अनुकूलश्च तावत्तपद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृद् महर्द्धिर्वृद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिदाशनः उद्भवः क्षोमणो देवः श्रीगर्भः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नेयोनयोनयः वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणव पृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोऽक्षजः ऋतुः सुदर्शनकाल परमेष्ठीपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्म महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञयिज्ञो ये ये मे येज्ञश्च क्रतुः सत्रम् सदाङ्गदिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस् सुमुखः सूक्ष्मस् सुघोषः सु फलस्तु हृदि मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापीनैकात्मा नैक कर्म हृदि वत्सरो वत्सरो वत्सी रत्नोधरेश्वरः धर्म कुब्धर्म दृद्धर्मी सदस क्षरमक्षरम् सहस्रांशुर्विधाता कृतलक्षणः रभस्तिलेमिः सत्तस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतवृद्धोक्ता कपिन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजिप्पुरु सप्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वम्पतिः जीवो विनयिता साक्षी मुकुन्दो विक्रमह अम्भो अम्भोनिधिरनन्तात्मा महो धधिशयोऽन्तकः अजो महार्घ स्वाभाम्यो जिरामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपुरस्त्रदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकङ्गनी दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधा स्वाङ्गो जितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् बलहानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसप्तमः सुधन्वा खण्ड परशु दारुणो द्रविण प्रदः दिवस्पृक् सर्व दृग्सो वाचस्पति रयो निजः निर्वाणम् भेषजम् भिषज सन्न्यासकृच्छम निष्ठा शान्तिः परायणम् शुभाङ्गः शान्ति दश्रृष्टा कुमुद कुवलेशयः गोहितो गोप वृषभाक्षो वृष अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेम कृत् शिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीर श्री श्रीनिवास श्री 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 श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोक त्रयाश्रयः स्वक्ष स्वङ्गश्चतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीश शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अत्युष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमित विक्रमः काल नेमिनिहा वीरः त्रिलोकात्मा त्रिलोकेश हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकमो महाकर्मा महातेजामोहो रगः महाकर्तुर्मयज्वा महायज्ञो महाहविः व्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूनः पूरयिता पुण्यः पुण्यकीर्तिररामयः मनोजगस्तीर्थघरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमलाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिस्सत्परायणः शूरसेनो यद् सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयोर्नलः दर्पहा दत्पदो दृक्तो दुर्धरो था पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शत मूर्तिः शतानः एको नैकस्य वक्तः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो श्चन्दनाङ्गी वीरः वृषभः शून्यो घृता क्षीरचरश्चरः मानदो मान्यो लोकस्वामी स्वामी सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेनो वृषोद्युतिधरः सर्व शत्रुभृतं वरः प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गो गता ग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः చతురాత్మా చతుర్భావ్చుర్వేద వివేకపాత్ సమావత్తో నివృత్మా దుర్జయో దురదిక్రమ దుర్లభో దుర్గమో దుర్గో దురావాసో దురారిహ దురారి శుభాంగోక సారంగ స్రుతం తుస్తంతు వర్ధన ఇంద్రకర్మా మహాకర్మా కృత కర్మా కృదార్గమ ఉద్భవ సుందర సుందో రనోచన न शृङ्गी जयन्तः सर्वी सुवर्ण बिन्दु रक्षोभ्यः सर्व, रक्षो सर्व वागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुद कुन्द कुन्द कुदा पर्जन्यपावनो निलः अमृताशोऽमृत सर्वज्ञः सर्वतो मुखः सुलभ सुव्रत सिद्धः शत्रुजिच्छत्रुतापनः निग्रोधो सहस्रार्चित् सप्त जिखुः सप्तैधा सप्तवाहनः अमूर्तिरन् घोचिन्त्यो भय हृद्भयनाशनः अनुबृहत्कृशस्थूलो गुण महान् अधुत स्वभृत स्वास्य प्राग्वंशो वंश धारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः आश्रम क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दाहिता दमः अपराजितः सर्वसहो नियन्तानियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रिया प्रियकृत्प्रीतिवर्धनः विहाय सगदिर्ज्योतिः सुरुचित्पुत भुक्विभुः सूर्यः सवितार विलोचनः सुखदो नैगजोऽग्रजः अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः सनात्सनातनतमत्कपिलः कपिरव्ययः स्वस्ति दः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरुद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूर पेशलो दक्षो दक्षिणहक्षमिणाम् वरः विद्वृत्तमो वीतभयः पुण्यः श्रवणकीर्तनः उत्तरणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशोऽ व्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधार निलयो धात्रा पुष्पहास प्रजागरः ऊर्ध्वरसपथाचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृप्राणजीवनः तत्त्वम् तत्र विदेकात्मा जन्म मृत्युजरातिगः सविता प्रपितामहः यज्ञो यज्ञपदिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यन्मन्नाद एव च आत्मयो निः जातो वैखानः सामगायनः देवकीनन्दन स्रष्टा क्षितीश पापनाशनः शङ्ख बृन्नन्दकीचक्रीशाङ्गधन्वा गदाधरः सर्वप्रहरणायुधः सर्वप्रधरणायि धवोन्नमयति वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदम् कीर्तनी यस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् ययिदम् शृणुयान् नित्यम् यश्चापि परिकीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वा। वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैष्यो धन समृद्धस्यात् क्षुद्रत् सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् भक्तिमान्यः सदोत्थाय शुजिस्तद्गत सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलान् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति भवत्य रोगोद्युगिमान् वररूप गुणान्वितः रोगात्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान् यतितरत्याशु पुरुष पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यम् भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा यातिर्ब्रह्म सनातनम् न वासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजराव्याधिभयम् नैवोपजायते इवंस्तवमधीयान श्रद्धा भक्ति समन्वितः युज्येतात्मसुख क्षान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यम् न लोभो न शुभा भवन्ति कृत भक्तानाम् पुरुषोत्तमे द्यौ स चन्द्रार्क नक्षत्रा खम् दिशो वासुदेवस्य वीर्येण विधतानि महात्मनः ससुरासुर स यक्षो जगत्पशे वर्ततेदम् कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजो बलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादि च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनाद् एको विष्णुर्म पृथद्भूतान्यनेकशः पृथग्भूतान्यनेकषः व्याप्य भूतात्मा भुङ्क्ते व्ययः स्तवम् भगवतो विष्णो व्यासेन कीर्तितम् प्रवेद्य इच्छेत् पुरुषस्येयत् प्राप्तुम् सुखानि च विश्वेश्वर भजम् देवम् जगत् प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् इति अर्जुनोवाच भक्तानामनुरक्तानाम् त्राता भव श्रीभगवानुवाच यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति व्यासम् वाच वासनाद् भुवनत्रयम् सर्वभूत वासुदेव नमोऽस्तु ते वासुदेव नमोस्तुत ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वरो वाच श्रीराम राम रामेति रमे रामे, रामे, रामे मनोरमे सहस्रनाम तत् श्रीराम राम रामेति रमे रामे मनोरमे सहस्र नाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्र नाम तत्तुल्यम् राम नाम वरानने राम नाम वरान नमोन्नम इति ब्रह्मो वाच नमोऽस्त्वनन्ताय सहस्र मूर्तये शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे न सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो श्री श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मा ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योग परित्राणाय साधूनाम् विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे वार्ता विषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्द मात्रम् विमुक्त दुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायति समर्पयामि